ॐ श्री दुर्गायै नमः। अध श्री दुर्गा सप्तशती त्रयोदशोऽध्याय। ध्यानम्। ॐ बालार्कमण्डलाभासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशवराभीतिर्धारयन्तीं शिवां भजे। ॐ ऋषिरुवाच एतत्ते कथितं भूप देवी माहात्म्यमुत्तमम् एवं प्रभावा सा देवी ययेदं दायते जगत् विद्या तदैव क्रियते भगवद्विष्णुमायया तया त्वमेष वैश्यश्च तदैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे तामुपैहि महाराजा शरणं परमेश्वरीम् आराधिता सैव नृणां भोगस्वर्गापवर्गदा। मार्कण्डेय उवाच इति तस्य वच श्रुत्वा सुरदौ स नराधिप प्रणिपत्य महाभागं तं ऋषिं शंसितव्रतं निर्विन्नोति ममत्वेन राज्यापहरणेन च जगाम सज्जस्तपसे स च वैश्यो महामुने सन्दर्शनार्धमम्बाया नदीपुलिन संस्थित स च वैश्यस्तपस्तेपे देवी सूक्तं परं जपन् तौ तस्मिन् पुलिने देव्या कृत्वा मूर्तिं महीमयीम् अर्हणां चक्रतुस्तस्या पुष्पधूपाग्नितर्पणैः निराहारौ यताहारौ तन्मनस्कौ समाहितौ ददतुस्तौ बलिं चैव निजगात्रासृगुक्षितम् एवं समाराधयतो स्त्रीभिर्वर्षैर्यतात्मनो परितुष्टा जगद्धात्री प्रत्यक्षं प्राह चण्डिका। देव्युवाच यत्प्राज्यते त्वया भूप त्वया च कुलनन्दन मत्तस्तत्प्राप्यतां सर्वं परितुष्टा ददामि तत्। मार्कण्डेय उवाच ततो वव्रे नृपो राज्यमविभ्रंस्यन्यजन्मनि अत्रैव च निजं राज्यं हतशत्रुबलं बलात् सोऽपि वैश्यस्ततो ज्ञानं वव्रे निर्विन्नमानस ममेत्यहमिति प्राज्ञ सङ्गविच्युतिकारकम्। देव्युवाच स्वल्पैरहो विंस्यपते स्वं राज्यं प्राप्स्यते भवान् हत्वा रिपूनस्खलितं तव तत्र भविष्यति मृतश्च भूय सम्प्राप्य जन्म देवाद्विवस्वत। सावर्णिको नाम मनुर्भवान् भुवि भविष्यति वैश्यवर्यत्वया यश्च वरोऽस्मत्तोऽभिवाञ्छितः तं प्रयच्छामि संसिज्यै तव ज्ञानं भविष्यति। मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यदाभिलषितं वरं बभूवान्तर्हिता सज्जो भक्त्या ताभ्यामभिष्टुता। एवं देव्या वरं लब्ध्वा सुरदौ क्षत्रियर्षभ सूर्याजन्म समासाद्य सावर्निर्भविता मनु। एवं देव्या वरं लब्ध्वा सुरदौ क्षत्रियर्षभ सूर्याजन्म समासाद्य सावर्निर्भविता मनुः क्लीं ॐ इति श्री मार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये सुरतवैश्ययोर्वरप्रदानं नाम त्रयोदशोऽध्याय। श्री सप्तशती देवी माहात्म्यं समाप्तम्। ॐ तत् सत् ॐ। सर्वश्री गुरुचरणारविन्दार्पणमस्तु। समस्तलोकाः सुखिनो भवन्तु।